ते वासुदेवाय। श्रीविष्णुसहस्रनामस्तोत्रम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य दुरदवक्त्राद्या पारिषद्या परशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमगल्मषं पराशरात्मजं वन्दे सुगतादं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे। ॐ नमो विष्णवे प्रभ विष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तरवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं सुबन्धकं कमर्चन्द प्राप्नुयुर्मानवा शुभं। को धर्म सर्वधर्माणां भवद परमो मदः किं जवन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोतितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो दिगतमो मदः। यद्भक्त्या पुण्डरीकाक्षं सभैरर्चेन्नर सदा। परमं यो महतेज परमं यो महतभः परमं यो महद्ब्रह्म परमं यपरायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययपिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे तस्मिन् प्रलयं यान्ति पुनरेव युगक्षये। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नानासहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तदा देवो भगवान् देवकी सुतः। अमृतां शुद्भवो बीजं शक्तिर्देविकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभ विष्णु महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता। अमृतां शुद्भवो भानुरिति बीजं देवकी नन्दन सृष्टिति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खभृनन्दकी चक्रीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसाम सामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानम्। क्षीरोदन्नप्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां मालाक्लुप्तास्तनस्फटिकमणिभिर्मुक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरतभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादनिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभ्रुवियत सुलनीलचन्द्रसूर्योच्चनेत्रे कर्णाभाषा शिरोदौर्मुखमविदघ्नो यस्य वास्तेमब्धिः अन्धस्थं यस्य विश्वं सुरनरगरगोभिः गन्धर्वदैत्यैः चित्रं रम्यम्यते तं त्रिभुवनभूषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं एकवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भावभैरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेवासं श्रीवत्सङ्गं कौसुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभु विष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुवेक्षणं सकारवक्षस्थलशोभि कौसुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्यामं मायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभव प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षि क्षेत्रनोक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमन् केशवः पुरुषोत्तमः सर्वशर्व शिवस्थानुर्भूतानिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो दादा विदा दादादृत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तोषस्तविष्टस्तविरो ध्रुवः अग्राकेशाश्वत कृष्णो लोहिताक्ष प्रदर्दनः प्रबुधस्तिक गुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुतमो दुरादर्श कृतज्ञकृतरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वद्रक्षुतः वृषाकपिरमेयात्मा सर्वयोग विनिसृतः सर्वसमना सत्य समात्मा समिध समः अमोक पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरो बभ्रुर्विषयो निशुचिश्रवाः अमृत शाश्वतस्थानुर्वरारोहो महातपाः सर्वग सर्वविद्वानु विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो। वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः भ्राजष्णुभोजनं भोक्ता सहिष्णु जगदाधिजः अनको विजयो जेदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरूर्जितः अधीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुधिः अनिर्देश बभु श्रीमान् अमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवास सदाङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचरितमनोहंस सुवर्णो भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृसिंह सन्तात सन्धिमान् स्थिरः अजो दुर्मर्शन शास्त्र विश्रुतात्मा सुरारिः गुरुर्गुरु तमोतम सत्य सत्य पराक्रमः निमिष निमिष सखी वाचस्परिदुदारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृत संभ्रमर्दनः अह संवर्तको वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधु जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशेष शिष्टकृत्युजिः सिद्धार्थ सिद्ध सङ्कल्प सिद्धि सिद्धि साधनः वृषके वृषभो वृषो वृष पर्वा वृषोदरः वर्धनो वर्धमानश्च विविध स्तुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुगो नैकरूप बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो दिदितर प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्र चन्द्रं शिरभास्कर द्युतिः अमृतांशुद्भवो भानुशजबिन्दु सुरेश्वरः औषधं जगदस्येतु सत्यधर्म पराक्रमः भूतभव्य भवनाद पावन पावनो नलः कामः कामकृत्कान्त काम कामप्रद प्रभुः युगाधिकृत्युगावर्तो नैकमयमाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदानन्दजित् इष्टो विशेषशिष्टगणीनंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतपरिदत प्राणप्राणदो वासवानुजः अपानिन्द्रदिष्टानम् अप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरोद्र्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारनुस्तार शूरशौर्यजनेश्वरः अनुकूल सदावर्त पद्मी पद्मनिवेक्षणः पद्मनाभ अरविन्दाक्ष पद्मगर्भशरीरभृत् महद्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अधुलशरभो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् संधिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानं दाशनः उद्भवक्षोभणो देवश्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यासाय व्यवस्थान संस्थान स्थानतो ध्रुवः परर्ति परमस्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नेह वीरशक्तिमदांशो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतु सुदर्शन काल परमिष्टि परिग्रह उग्र संवत् सर्वदक्षो विश्रामो विश्वदक्षिणः विस्तार सावनस्थानु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अन्यर्विणस्तविष्टोभुर्धर्म युवो महामगः नक्षत्रनिमि नक्षत्र क्षम क्षम समीहनः यज्ञो महेज क्रतु सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृद सुमुख सूक्ष्म सुगोग सुगत सुहृद मनोहरो जित क्रोध वीर बाहुर्विदारणः स्वापिन स्वशो व्यापी नैकात्म नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भोधनेश्वरः धर्मकुद्धर्मकृद्धर्मे सहस्रक्षरमक्षरम् अविज्ञात सहस्रांशुर्विदाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो बुधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगोपदुर्गोप्त ज्ञानगम्य पुरातनः शरीरभूत भृद्भोत कबीन्द्रो भूरिदक्षिणः सोमपोमृतभ सोम पुरिजित् पुरुषोत्तमः विनयोजय सत्यसन्धो दार्शः सत्वदाम्पतिः जीवो विनयदासक्षि मुकुन्दो मितविक्रमः अम्बोनिन्द्र नन्दात्मा महोदिशयोन्दकः अहो अहमजार्व स्वाभाव्य जिदामित्र प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिभद्रत शान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुशेन कनकाङ्गदी गुह्य गभीरो गघ्न गुप्त चक्रगदाधरः वेदस्वङ्गो जित कृष्णोदर सङ्घर्षणच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगति सप्तमः सुधन्वकण्ड परिशोधानो द्रवणपथः दिवस सर्वदृग्व्यासो वाजस्वरिदयोनिजः त्रिसमसमग समनिर्माणं भिषगं भिषग सन्न्यासकृष्ण शान्तो निशा शान्तिपरायणं शुभाङ्ग शान्ति दशश कुमुद कुबलेशेख गोहितो गोपतिर्गुप्त वृषभाक्ष वृषप्रियः अनिवर्ति निवृतात्म संक्षेत क्षमकृच्छिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमतामरः श्रीदशिष श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रय श्रीमालोकत्रयाश्रयः स्वच्छ शृङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिचनु संशयः उदयन सर्वदक्ष निश शाश्वतस्तरः भूषयो भूषणो बुधिर्विशोग शोकनाशनः अर्चिष्मानर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरोध प्रत्येक विक्रमः कालनेमिनिका वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशका हरिः कामदेव कामबाल कामिकान्त कृतागमः अन्यदेश वपु विष्णु वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्म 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 ब्रह्मवर्धनः ब्रह्म विद्ब्राह्मणो ब्रह्मि ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि सव्य सव प्रिय स्वतं स्तुति स्तोदरणप्रियः पूर्णपुरे इदा पुण्य पुण्यकृति रामयः मनुजवस्तीर्थकरो वसुरिदा वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुमनाहविः सद्गति सकृति सता सद्बुद्धि सत्परायणः शूरसेनो यदुशश सन्निवास स्यामुनिः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो धृतो दुर्धरो दभराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनैक सवाकाकै तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमङ्गो वराङ्ग चङ्गजाङ्गदी वीरकाभिशमशून्यो कृताचिल चञ्चलः अमानि मानदो मान्यो लोकस्वामी लोकधृत् सुमेधामेध जोधन्य सत्यमेधा धराधरः तेजो वृषो दुधिधर सर्वशतं प्रताम्बरः। निग्रहो निग्रहोऽप्यङ्गो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विधेदपात् समावर्तन निवृत्तात्मा दुर्जय दुर्दिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावास दुरारिः शुभाङ्गो लोक सारङ्ग सुदन्तु सन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कथागमः उद्भव सुन्दर सुन्दर रत्ननभ सुलोचनः अर्को वज सरशृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दु रक्षोभ सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाबुधो महानिधिः कुमुद कुन्द्र कुन्द पर्जन्य पावनो नलः अमृताशु मृतोप सर्वज्ञ सर्वतोमुखः सुलभ सुहृद सिद्ध शत्रुजि चतुर्थाभिनः नैग्रदोदुम्बर श्वत्थ चानू नन्द्रनिषूदनः सहस्राक्षि सप्तजिह्व सप्तैद सप्तवाहिनः अमूर्तरणिकोचिन्त्यो भयकृद्भयनाशनः अनुर्भृगं कृजस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वस्य प्राग्वंशो वंशवर्धनः द्वारभृत्कदिदो योगी योगीश सर्वकामदः आश्रम श्रमण क्षाम सुवर्णो वायुवाहिनः धनुर्धरो धनुर्वेदो दण्डो दैमिदात्मकः अपराजित सर्वसखो नियन्ता नियमो यमः सत्त्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्राय प्रियार्कुर्क प्रियकृत प्रतिवर्धनः विकासद्गतिर्ज्योति सूर्यज्योतिः बुभुः रविर्विरोचन सूर्य सविता रविरोचनः आनन्दहुत बुद्भोक्ता सुगतो नैकजोकृजः अनिर्वीण सदामर्षि रोगाधिष्ठानमद्भुतः सना सना तनतम कपिल कपिरापयः स्वस्तिद स्वस्ति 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 भुत् स्वस्ति दक्षिणः अरोद्रकुण्डली चक्रे विक्रम उचित शासनः शब्दाधिका शब्दसखा शिशिर शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिण क्षमिणाम्बरः विद्वतम बीदभय पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिका पुण्यो दुःस्वप्ननाशनः वीरकारक्षण सन्तो जीवन पर्यवस्थितः आनन्दरूप आनन्द श्रीजित पन्योर्भयपकः चतुरसोग वीरात्म विदिशो व्याधिशोदिशः अनादिर्भुर्भुव लक्ष्मी सूर्य रुजराङ्गदः जनु जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दादा पुष्पास प्रजाग्रह ऊर्धக सप्तदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्व विधेगात्म जन्म मृत्युजराधिकः भूर्भुवस्सः सविता प्रपितामहः यज्ञ परितज्ञ यज्ञाङ्ग यज्ञवाक्नः यज्ञं प्रत्यज्ञ कृतज्ञ यज्ञ यज्ञसाधनः यज्ञान्तकृतः गुह्य अन्नान्नाद एव च आत्मयोनि संजदो वैखान समगायनः देवकीनन्दन शचतीशित पावनाशनः शङ्खबृन्दगी चक्रे शाङ्गधन्व गदाधरः रदाङ्गपाणि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ओन्दमैति वनमाली गदी शङ्गी शङ्गी चक्रिचनदगी श्रीमन्नारायणो विष्णु वासुदेव प्रेक्षितो वनमाली गदी शङ्गी शङ्गी चक्रिचनदगी श्रीमन्नारायणो विष्णु वासुदेव प्रेक्षितो वनमाली गदी शङ्गी शङ्गी चक्रिचनदगी श्रीमन्नारायणो विष्णु वासुदेव प्रेक्षितो श्री वासुदेव प्रेक्षितो ओम नमः इति इति तङ्कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्या नामशेषणं प्रकृतं य इदं शृणुयात् नित्यं इच्छाभि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्वमूत्रे हजमानवः वेदान्तगो ब्राह्मण स्वक्षत्रियो विजयी भवेत् वैश्वधन समृद्ध्या साक्षुत्र सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कमी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्य सदोदाय शुद्धिगतमानसः सहस्रं वासुदेवस्य नाम्ना मिदं प्रकृतयेत् यश प्राप्नोति बिभ्रं याति पराधनमय जपज अजलं श्रेय प्राप्नोति श्रेय प्राप्नोतनुत्तमं न भयङ्कोचिदाप्नोति वीरं तेजश्च विन्दति भवति रोगो द्वितीवान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगबन्धो मुतेजबन्धनात् वैर्मुच्यते बीजसमुच्यते अमनापदः दुर्गानति पुरुष पुरुषोत्तमं सुवर्णाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेव श्रियो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मी आदि ब्रह्म सनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्युञ्जरा व्याधि भयं नैवोपजायते इमं सर्वं मदीयान श्रद्धा भक्ति समन्वितः युजेतात्म सुखक्षान्ति श्रीधर देशमतिकृतिभिः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे देवस्य चन्द्रार्क नक्षत्रं कं दिशोधर्महोदिः वासुदेवस्य वीर्येण विदरदानिमार्पणः सहस्रासुर गन्धर्वं साक्षरराक्षसं जगदशे वर्तते कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मन्यं क्षेत्रं चरण एव च सर्वगमनामाचार प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋषिपितरो देवा महाभूतानि धातवः जङ्गमा जगमुञ्चतं जगन्नारायणोद्भवं योगज्ञानं तदा सङ्ख्यं विद्याशिल्पति कर्म च वेदशास्त्राणि विज्ञानमेध सर्वं जनार्दनात् एको विष्णु महद्भुतं पृथक् भूतान्यनेकशः त्रैलोक्यां व्याप्य बुद्धात्मा भुक्ते विश्वभगव्यः इमं श्रवं भगवतो विश्ववासेन कीर्तितं फणेते इच्छत् श्रेय प्राप्नुं सुखानि च विश्वेश्वरमजं देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्ष नदे अन्तिपराभवं नदे अन्तिपराभवं नमैति श्री अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानां वृत्तानां त्राता भवजनार्दन श्री भगवान् उवाच यो नाम सहस्रेण स्तोतुमिच्छति पाण्डव सुखमेकेन श्लोकेन स्तुदेव न संशयः सुदेव न संशयो नमेति श्री व्यास उवाच वासनाद्वासुदेवस्य वासुदेवं भुवनत्रयं सर्वभूत निवासोदे वासुदेव नमोस्तुते श्री वासुदेव नमस्तुतो नमेति श्री पार्वती उवाच केनोपायेन लघुना विष्णु नाम सहस्रकं पट्टितर्पण्डितन्यत्र सोढुमिच्छाम्यहं प्रभु श्री ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम नाम वराननो नमेति श्री ब्रह्मवाच नमस्तनन्दाय सहस्रमूर्ते सहस्रपादाय शिरोर्भाग्वे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगधारणे नमः सहस्रकोटिगधारणे नमो नमेति श्री संजय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो बुधिर्ध्रुवा निधिर्मधिर्मम श्री भगवान् उवाच अनन्याचिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे अर्थाभिशनाशितलतभेदा कोरेशे वर्तमानाः सत्कृत नारायण शब्दमात्रं मुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ नमो भगवते वासुदेवाय। Thank you.